Congress President Mallikarjun Kharge and Congress Parliamentary Party Chairperson Sonia Gandhi pay floral tribute to India's first Prime Minister Jawaharlal Nehru on his death anniversary at his memorial Shantivan in Delhi. प्रजापतिश्च रतिगर्भे अन्तरजायमानः बहुधा विजायते तस्य योनिं परिपश्यन्ति धीरा तस्मिन्ह तत्त्रभुवना निविश्वा जो देवेभ्य आत पतिजो देवानां पुरोहितः पूर्वो जो देवेभ्यो जातो नमो रुचाय ब्राह्मये रुचं ब्राह्मन् जनयन्तो देवा अग्रे तद्ब्रुवन्न जस्त्वैवं ब्राह्मणो विद्यातस्य देवा अशन्वशे श्रीश्च ते लक्ष्मीश्च पत्न्या वहो रात्रे पार्श्वे नक्षत्राणि रूपमस्विनं व्यातम् इष्णन्निखाना मुम्मतिखाण सर्वलोकम् महिखाण हरिः ओम् नमस्ते रुद्रमन्यव उतो सखिखवे नमः बाहुव्या मुतते नमः जाते रुद्र शिवातनूर घोरा पापकाशिनी दयान तन्वा शन्तमया गिरिशन्ता विचाकशीः यामी कुंभिरिसन्तहस्ते विभर्तिस्तवे शिवाङ्गिरित्रता